विदे विकनसे नमः शूद्रानामन्यक्लुप्तानां नेत्रं यस्य स्थिरीकृतं श्रोत्रं वैखान संबंधे भगवत् कर्म सूचकं नारायणस्पिता यस्य माता चापि हरिप्रिया ब्रह्मादिमन यस्याः तस्मै श्री विकनसे नमः श्री लक्ष्मी नारायणाभ्यां नमः श्रीमते विकनसे नमः मृगवरे चत्रकश्यपेभ्यो नमः ओम नमस्तसे नमस्तदस्पतये नमः सखीनां पुरोगानां चक्षुषे नमो दिवे नमः पृथिव्यै सप्रदसभां मे गोपाय ये च सत्यासभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपासताम् सर्वेभ्यो श्रीमहाभागवतजनेभ्यो नमः भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवदानुगृहीतो भगवदानुध्यातो भगवन्ध्यात्मा भगवत्कर्म करिष्यामि तद्भगवान् अनुमन्यताम् अपक्रामन्तु भूतानि पिशाचाः प्रेतगुह्यकाः ये चात्र निवसन्ते देवता भुवि सन्ततम् अपसर्पन्तु ये भूता भुवि संस्थिताः ये